निर्वसे महि देवहितं जगायो सरमेन्नो सरदो आन्ति देवा जत्रानचग्रा धरसन्धरो नाम पुरासो जत्रपितरो भवन्ति मानो मध्यारे निगतायुगान्तो आदित्यो रदितिरन्तरिक्षमदितिर्माता सविता समुद्रा पृथिवे देवा आदितिः पञ्चजला आदित्यजातमदित्यजातवाम योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरावः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्पृथिवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेविहितो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरु व्रजाभ्यो भयन्नः वासुभ्यः इदं शरणर्पिचक्रामे त्रेधानि दधे पदं समोढमस्य पाकुसुरे स्वाहा श्रेष्ठते लक्ष्मे च पुण्य पौरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातं वायुषं निगाळ ॐ वैगाण सर्वलोकां वैगाण